अत्र ओम नमः गंध पुष्प भंसाय नमः। गंध पुष्प भंसाय नमः। गंध पुष्प भंसाय नमः। ओम नमः गंध पुष्प मनसदिव्याय पूजा कर्म करिष्यामि। ओम नमः गंध पुष्पे ओम नमः गंध पुष्प मनसदिव्याय पूजा कर्म करिष्यामि। जगत कार जगत गौरी मनसा सिद्ध योगिनी वैष्णवी नागमणि शैवी तथा नागेश्वरी जगत कार प्रिया देवी तथा विश्व हरितुच महाज्ञान विभाजैव साधवी विश्व पूजिता नागशंकरी नामानि पूजा काले चैव पठेत् तस्य सर्पभयनास्ति तस्य वंश उद्भावश्यत। नमस्ते गन्धपुष्पे श्री मनसा दिव्याय पूजां कर्मां करिष्यामि। ओम नमः गन्धपुष्पे ओम नमः गन्धपुष्पे गब्बदुर्गाय नमः। नमः गन्धपुष्पे कमल मिश्रित गब्बदुर्गाय नमः। ओम नमः गन्धपुष्पे नमः। ओम नमः गन्धपुष्पे पद्मासुगन्धाय नमः। ओम नमः श्री माता ओम नमः